श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकि रामायणं बालकांडं पंचचत्वारिंशः सर्गः। विश्वामित्रवचः श्रुत्वा राघवः सह लक्ष्मणः विस्मयं परमं गत्वा विश्वामित्रमथाब्रवीत्। अत्यद्भुतमिदं ब्रह्मन् कथितं परमं त्वया, गङ्गावतरणं पुण्यं सागरस्यापि पूरणम्। क्षणभूतेव नवरात्रिः संवृत्तेयं परन्तप, इमां चिन्तयतो सर्वां निखिलेन कथां तव। तस्य सा शर्वरी सर्वा मम सौमित्रिणा सह, जगाम चिन्तयानस्य विश्वामित्रकथां शुभां। ततः प्रभाते विमले विश्वामित्रं तपोधनम्, उवाच राघवो वाक्यं कृताहनेकमरिन्दमः। गता भगवती रात्रिः श्रोतव्यं परमं श्रुतम्, तराम सरितां श्रेष्ठां पुण्यां त्रिपथगां नदीं। नौरेषा हि सुखास्तीर्णा ऋषीणां पुण्यकर्मणां, भगवन्तम् इह प्राप्तं ज्ञात्वा त्वरितमागता। तस्य तद्वचनं श्रुत्वा राघवस्य महात्मनः, संतारं कारयामास सर्षिसङ्घस्य कौशिकः। उत्तरं तीरमासाद्य सम्पूज्य ऋषिगणं ततः, गङ्गाकूले निविष्टास्ते विशालां ददृशुः पुरीं। ततो मुनिवरस्तूर्णं जगाम सह राघवः, विशालां नगरीं रम्यां दिव्यां स्वर्गोपमां तदा। अथ रामो महाप्राज्ञो विश्वामित्रं महामुनिं, पप्रच्छ प्राञ्जलिर्भूत्वा विशालाम् उत्तमां पुरीं। कथमो राजवंशोऽयं विशालायां महामुने, श्रोतुमिच्छामि भद्रं ते परं कौतूहलं हि मे। तस्य तद्वचनं श्रुत्वा रामस्य मुनिपुङ्गवः, आख्यातुं तत्समारेभे विशालायाः पुरातनम्। श्रूयतां रामशक्रस्य कथां कथयतः श्रुताम्, अस्मिन् देशे हि यद्वृत्तं शृणु तत्त्वेन राघव। पूर्वं कृतयुगे रामदितेः पुत्रा महाबलाः, अदितेश्च महाभागा वीर्यवन्तः सुधार्मिकाः। ततस्तेषां नरव्याघ्र बुद्धिरासीन् महात्मनाम्, अमरा विजराश्चैव कथं स्यामो निरामयाः। तेषां चिन्तयतां तत्र बुद्धिरासीद्विपश्चिताम्, क्षीरोदमथनं कृत्वा रसं प्राप्स्याम तत्र वै। ततो निश्चित्य मथनं योक्त्रं कृत्वा च वासुकिं, मन्थानं मन्दरं कृत्वा ममन्थुः अमितौजसः। अथ वर्षसहस्रेण योक्तृसर्पशिरांसि च
वमन्तोति विषं तत्र ददंशुर्दशनैः शिलाः उत्पपाताग्निसङ्काशं हालाहलमहाविषम् तेन दग्धं जगत्सर्वं सदेवासुरमानुषम् अथ देवा महादेवं शङ्करं शरणार्थिनः जगमुः पशुपतिं रुद्रं त्राहि त्राहीति तुष्टुवुः एवमुक्तस्ततो देवैः देवदेवेश्वरः प्रभुः प्रादुरासीत् ततोऽत्रैव शङ्खचक्रधरो हरिः उवाचैनं स्मितं कृत्वा रुद्रं शूलधरं हरिः दैवतैर्मथ्यमाने तु यत्पूर्वं समुपस्थितं तत्त्वदीयं सुरश्रेष्ठ सुराणामग्रतो हि यत् अग्रपूजामिह स्थित्वा गृहाणेदं विषं प्रभो इत्युक्त्वा च सुरश्रेष्ठः तत्रैवान्तर्धीयत देवतानां भयं दृष्ट्वा श्रुत्वा वाक्यं तुषार्गणः हालाहलं विषं घोरं सञ्जग्राहामृतोपमम् देवान् विसृज्य देवेषु जगाम भगवान् हरः ततो देवासुराः सर्वे ममन्तु रघुनन्दन प्रविवेशाथ पातालं मन्थानः पर्वतोत्तमः ततो देवाः स गन्धर्वाः तुष्टुवुर्मधुसूदनम् त्वं गतिः सर्वभूतानां विशेषेण दिवौकसां पालयास्मान् महाबाहो गिरिमुद्धर्तुमर्हसि इति श्रुत्वा हृषीकेशः कामठं रूपमास्थितः पर्वतं पृष्ठतः कृत्वा शिष्ये तत्रो दधौ हरिः पर्वताग्रं तु लोकात्मा हस्तेनाक्रम्य केशवः देवानां मध्यतः स्थित्वा ममन्थ पुरुषोत्तमः अथ वर्षसहस्रेण आयुर्वेदमयः पुमान् उदतिष्ठत् सुधर्मात्मा सदण्डः सकमण्डलुः पूर्वं धन्वन्तरिर्नाम अप्सराश्च सुवर्चसः अप्सु निर्मथना देव रसात् तस्माद्वरस्त्रियः उत्पेतुः मनुज श्रेष्ठ तस्मादप्सरसो भवन् षष्टिः कोट्यो भवन्स्तासाम् अप्सराणां सुवर्चसाम् असंख्येयास्तु काकुत्स्थ यास्तासां परिचारिकाः न ताः स्म प्रतिगृह्णन्ति सर्वे ते देवदानवाः अप्रतिग्रहणादेव तावै साधारणाः स्मृताः वरुणस्य ततः कन्या वारुणी रघुनन्दन उत्पपात महाभागा मार्गमाणा परिग्रहम् पितेह पुत्रान् तां राम जगृहुर्वरुणात्मजाम् अदितेस्तु सुता वीर जगृहुस्तामनिन्दिताम् असुरास्तेन दैतेयाः सुरास्तेनादितेः सुताः हृष्टाः प्रमोदिताश्चासन् वारुणी ग्रहणात् सुराः उच्चैः श्रवाहय श्रेष्ठो मणिरत्नं च कौस्तुभम् उदतिष्ठन्नर श्रेष्ठ तथैवामृतमुत्तमम्
अथ तस्य कृते राम महानासीत् कुलक्षयः आदितेस्तु ततः पुत्रा दितिपुत्रानयोधयन् एकतामगमन् सर्वे असुरा राक्षसैः सह युद्धमासीन् महाघोरं वीरत्रैलोक्यमोहनं यदा क्षयं गतं सर्वं तदा विष्णुर्महाबलः अमृतं सोहरत्तूर्णं मायामास्थाय मोहिनीं ये गताभिमुखं विष्णुम् अक्षरं पुरुषोत्तमं सम्पिष्टास्ते तदा युद्धे विष्णुना प्रभविष्णुना आदितेरात्मजा वीरादितेः पुत्रान् निजघ्निरे अस्मिन् घोरे महायुद्धे दैतेयादित्ययोर्भृशं निहत्य दितिपुत्रांस्तु राज्यं प्राप्य पुरन्दरः शशास मुदितो लोकान् सर्षिसङ्घान् सचारणान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चचत्वारिंशः सर्गः।